गजानन भूतगणादिसेविता कपित्थजम्बूफलचारुभक्षणम् उमासुतशोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम् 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 गजानन भूतगणादिसेविता कपित्थजम्बूफलचारुभक्षणम् उमासुतशोकविनाशकारकं
उमासुतशोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम् गजाननभूतगणादिसेवितम् कपित्थजम्बूफलचारुभक्षणम् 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 उमासुतशोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम् गजाननभूतगणादिसेवितम्
कपित्थजम्बूफले चारु भक्षणम् मासुतशोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम् गजाननभूतगणादिसेवितम् कपित्थजम्बूफले चारु भक्षणम् मासुतशोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम् गजाननभूतगणादिसेवितम् कपित्थजम्बूफले चारु भक्षणम् मासुतशोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम् गजाननभूतगणादिसेवितम् कपित्थजम्बूफले चारु भक्षणम् मासुतशोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम् गजाननभूतगणादिसेवितम् कपित्थजम्बूफले चारु भक्षणम् मासुतशोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम् गजाननभूतगणादिसेवितम् कपित्थजम्बूफले चारु भक्षणम् मासुतशोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम् गजाननभूतगणादिसेवितम् कपित्थजम्बूफले चारु भक्षणम् मासुतशोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम् गजाननभूतगणादिसेवितम् कपित्थजम्बूफले चारु भक्षणम् मासुतशोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम् गजाननभूतगणादिसेवितम् कपित्थजम्बूफले चारु भक्षणम् मासुतशोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम् गजाननभूतगणादिसेवितम् कपित्थजम्बूफले चारु भक्षणम् मासुतशोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम् गजाननभूतगणादिसेवितम् कपित्थजम्बूफले चारु भक्षणम् मासुतशोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम् गजाननभूतगणादिसेवितम् कपित्थजम्बूफले चारु भक्षणम् मासुतशोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम् गजाननभूतगणादिसेवितम् कपित्थजम्बूफले चारु भक्षणम् मासुतशोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम् गजाननभूतगणादिसेवितम् कपित्थजम्बूफले चारु भक्षणम् मासुतशोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम् गजाननभूतगणादिसेवितम् कपित्थजम्बूफले चारु भक्षणम् मासुतशोकविनाशकारकं
विनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम् गजानन भूतगणादिसेवितम् कपित्थजम्बूफलचारुभक्षणम् मासुतशोकविनाशकारकं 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 नमामि विघ्नेश्वरपादपङ्कजम् गजानन भूतगणादिसेवितम् कपित्थजम्बूफलचारुभक्षणम्
कपित्थजम्बूफले चारुभक्षणम् मासुतशोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम् गजाननभूतगणादिसेवितम् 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 कपित्थजम्बूफले चारुभक्षणम् मासुतशोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्
पादपङ्कजम् गजानन भूतगणादिसेवितम् कपित्थजम्बूफलचारुभक्षणम् मासुतशोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम् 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 गजानन भूतगणादिसेवितम् कपित्थजम्बूफलचारुभक्षणम्
शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम् गजानन भूतगणादिसेवितम् कपित्थजम्बूफलचारुभक्षणम् शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम् गजानन भूतगणादिसेवितम् कपित्थजम्बूफलचारुभक्षणम् शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम् गजानन कपित्थजम्बूफलचारुभक्षणम् शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम् गजानन भूतगणादिसेवितम् कपित्थजम्बूफलचारुभक्षणम् शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम् गजानन भूतगणादिसेवितम् कपित्थजम्बूफलचारुभक्षणम् शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम् गजानन कपित्थजम्बूफलचारुभक्षणम् शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम् गजानन भूतगणादिसेवितम् कपित्थजम्बूफलचारुभक्षणम् शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम् गजानन भूतगणादिसेवितम् कपित्थजम्बूफलचारुभक्षणम् शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम् गजानन कपित्थजम्बूफलचारुभक्षणम् शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम् गजानन भूतगणादिसेवितम् कपित्थजम्बूफलचारुभक्षणम् शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम् गजानन भूतगणादिसेवितम् कपित्थजम्बूफलचारुभक्षणम् शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम् गजानन कपित्थजम्बूफलचारुभक्षणम् शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम् गजानन भूतगणादिसेवितम् कपित्थजम्बूफलचारुभक्षणम् शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम् गजानन भूतगणादिसेवितम् कपित्थजम्बूफलचारुभक्षणम् शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम् गजानन भूतगणादिसेवितम्
उमासुतशोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम् गजानन भूतगणादिसेवितम् कपित्थजम्बूफलचारुभक्षणम् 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 उमासुतशोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम् कपित्थजम्बूफलचारुभक्षणम् उमासुतशोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्